मिथ्या जगदधिष्ठाना मुक्तिदा मुक्तिरूपिणी। लास्यप्रिया लयकरी लज्जारम्भादिवन्दिता। भवदा वसुधा वृष्टिः पापारण्यदवानला। दौर्भाग्यतूलवातूला जराध्वान्तरविप्रभा। भाग्याब्धिचन्द्रिका भक्तचित्तकेकि घना घना। रोगपर्वतदम्बोळि मृत्युदारुकुठारिका। महेश्वरी महाकाली महाग्रासा महाशना। अपर्णा चण्डिका चण्डमुण्डा सुरनिषूदिनी। क्षराक्षरात्मिका सर्वलोकेशी विश्वधारिणी। त्रिवर्गधात्री सुभगा त्र्यम्बका त्रिगुणात्मिका। स्वर्गापवर्गदा शुद्धा जपा पुष्पनिभाकृतिः। ओजोवती द्युतिधरा यज्ञरूपा प्रियव्रता। दुराराध्या दुराधर्षा पाटली कुसुमप्रिया। महती मेरुनिलया मन्दार कुसुमप्रिया। वीराराध्या विराड्रूपा विरजा विश्वतोमुखी। प्रत्यग्रूपा पराकाशा प्राणदा प्राणरूपिणी। मार्ताण्ड भैरवाराध्या मन्त्रिणी नष्टराज्यदूः। त्रिपुरेशी जयत्सेना निस्त्रैगुण्या परापरा। सत्यज्ञानानन्दरूपा सामरस्य परायणा। कपर्दिनी कलामाला कामधुः कामरूपिणी। कलानिधिः काव्यकला रसज्ञा रससेवदिः। पुष्टा पुरातना पूज्या पुष्करा पुष्करेक्षणा। परं ज्योतिः परं धाम परमाणुः परात्परा। पाशहस्ता पाशहन्त्री परमन्त्रविभेदिनी। मूर्ता मूर्ता नित्यतृप्ता मुनिमानसहंसिका। सत्यव्रता सत्यरूपा सर्वान्तर्यामिनी सती। ब्रह्माणि ब्रह्मजननी बहुरूपा बुधार्चिता। प्रसवित्री प्रचण्डाज्ञा प्रतिष्ठा प्रकटाकृतिः। प्राणेश्वरी प्राणदात्री पञ्चाशत्पीठरूपिणी। विशृङ्खला विविक्तस्था वीरमाता वियत्प्रसूः। मुकुन्दा मुक्तिनिलया मूलविग्रहरूपिणी। भावज्ञा भवरोगघ्नी भवचक्रप्रवर्तिनी। छन्दस्सारा शास्त्रसारा मन्त्रसारा तलोदरी। उदारकीर्तिरुद्दाम वैभवा वर्णरूपिणी। जन्म मृत्युजरा तप्त जन विश्रान्तिदायिनी। सर्वोपनिषदुद्दुष्टा शान्त्यतीत कलात्मिका। गम्भीरा गगनान्तस्था गर्विता गानलोलुपा। कल्पनारहिता काष्ठा कान्ता कान्तार्धविग्रहा। कार्यकारणनिर्मुक्ता कामकेलितरङ्गिता। कनत्कनकताटङ्का लीला विग्रहधारिणी। अजाक्षय विनुर्मुक्ता मुग्धा क्षिप्रप्रसादिनी। अन्तर्मुख समाराध्या बहिर्मुख सुदुर्लभा। त्रयी त्रिवर्ग निलया त्रिस्रा त्रिपुरमालिनी। निरामया निरालम्बा सात्मा रामा सुधा श्रुतिः। संसार पङ्क निर्मग्न समुद्धरण पण्डिता। यज्ञप्रिया यज्ञकर्त्री यजमानस्वरूपिणी। धर्माधारा धनाध्यक्षा धनधान्य विवर्धिनी। विप्रप्रिया विप्ररूपा विश्वभ्रमणकारिणी। विश्वग्रासा विद्रुमाभा वैष्णवी विष्णुरूपिणी। अयोनिर्योनि निलया कूटस्था कुलरूपिणी। वीरगोष्ठी प्रिया वीरा नैष्कर्म्यानादरूपिणी। विज्ञानकलना कल्या विदग्धा वैन्दवासना। तत्त्वाधिका तत्त्वमयी तत्त्वमर्धस्वरूपिणी। सामगानप्रिया सौम्या सदा शिवकुटुम्बिनी। सव्यापसव्यमार्गस्था सर्वापद्विनिवारिणी। स्वस्था स्वभाव मधुरा धीरा धीर समर्चिता। चैतन्याढ्य समाराध्या चैतन्य कुसुमप्रिया। सदोदिता सदा तुष्टा तरुणादित्यपाटला। दक्षिणा दक्षिणाराध्या धरस्मेरमुखाम्बुजा। कौलिनी केवला नर्घ्य कैवल्य पददायिनी। स्तोत्रप्रिया स्तुतिमती श्रुति संस्कृत वैभवा। मनस्विनी मानवती महेशी मङ्गलाकृतिः। विश्वमाता जगद्धात्री विशालाक्षी विरागिणी। प्रगल्भा परमोदारा परामोदा मनोमयी। व्योमकेशी विमानस्था वज्रिणी वामकेश्वरी। पञ्चयज्ञप्रिया पञ्चप्रेतमञ्चाधिशायिनी। पञ्चमी पञ्चभूतेशी पञ्चसङ्ख्योपचारिणी। शाश्वती शाश्वतैश्वर्या शर्मदा शम्भुमोहिनी। धराधरसुता धन्या धर्मिणी धर्मवर्धिनी। लोकातीता गुणातीता सर्वातीता समात्मिका। बन्धूककुसुमप्रख्या बाला लीला विनोदिनी। सुमङ्गली सुखकरी सुवेषाढ्या सुवासिनी। सुवासिन्यर्चन प्रीता शोभना शुद्धमानसा। बिन्दुतर्पण सन्तुष्टा पूर्वजा त्रिपुराम्बिका। दशमुद्रा समाराध्या त्रिपुरा श्रीवशङ्करी। ज्ञानमुद्रा ज्ञानगम्या ज्ञानज्ञेयस्वरूपिणी। योनिमुद्रा त्रिखण्डेशी त्रिगुणाम्बा त्रिकोणगा। अनगाद्भुतचारित्रा वाञ्छितार्थप्रदायिनी। अभ्यासातिशयज्ञाता षडध्वातीतरूपिणी। अव्याजकरुणामूर्तिरज्ञानध्वान्तदीपिका। आबालगोपविदिता सर्वानुल्लङ्घ्य शासना। श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी। श्रीशिवा शिवशक्त्यैक्यरूपिणी ललिताम्बिका। एवं श्रीललिता देव्या नाम्नां साहस्रकं जगुः। इति श्रीब्रह्माण्डपुराणे उत्तरखण्डे श्रीहयग्रीव अगस्त्यसंवादे श्रीललिता रहस्यनाम साहस्रस्तोत्रकथनं नाम द्वितीयोऽध्यायः समाप्तः। अथ श्रीललिता सहस्रनामस्तोत्र फलस्तुतिः। इत्येतन्नाम साहस्रं कथितं ते घटोद्भव। रहस्यानां रहस्यं च ललिता प्रीतिदायकम्। सर्वापमृत्युशमनं कालमृत्युनिवारणम्। सर्वज्वरार्तिशमनं दीर्घायुष्यप्रदायकम्। अनेन सदृशं स्तोत्रं न भूतं न भविष्यति। सर्वरोगप्रशमनं सर्वसम्पत्प्रवर्धनम्। पुत्रप्रदमपुत्राणां पुरुषार्थप्रदायकम्। इदं विशेषात् श्रीदेव्याः स्तोत्रं प्रीतिविधायकम्। जपे नित्यं प्रयत्नेन ललितोपास्ति तत्परः। प्रातः स्नात्वा विधानेन सन्ध्याकर्म समाप्य च पूजागृहं ततो गत्वा चक्रराजं समर्चयेत्। विद्यां जपे सहस्रं वा त्रिशतं शतमेव वा। रहस्य नाम साहस्रम् इदं पश्चात्पठे नरः। जन्म मध्ये सकृच्चापि यये तत्पठते सुधीः। तस्य पुण्यफलं वक्ष्ये शृणु त्वं कुम्भसम्भव। गङ्गादि सर्वतीर्थेषु यस्नायात् कोटिजन्मसु। कोटिलिङ्गप्रतिष्ठां च यः कुर्यादविमुक्तके। कुरुक्षेत्रे तु यो दद्यात् कोटिवारं रविग्रहे। कोटि सुवर्णभाराणां श्रोत्रियेषु द्विजन्मसु। यः कोटिं हयमेधानाम् आहरेद्गाङ्गरोधसि। आचरेत् कूपकोटिर्यो निर्जले मरुभूतले। दुर्भिक्षे यः प्रतिदिनम् कोटिब्राह्मणभोजनम्। श्रद्धया परया कुर्यात् सहस्रम् परिवत्सरान्। तत्पुण्यम् कोटिगुणितम् भवेत् पुण्यमनुत्तमम्। रहस्य नाम साहस्रे नाम्नोऽप्येकस्य कीर्तनात्। रहस्य नाम साहस्रे नामैकमपि यः पठेत्। तस्य पापानि नश्यन्ति महान्त्यपि न संशयः। नित्यकर्माननुष्ठानात् निषिद्धकरणादपि यत्पापं जायते पुंसाम् तत्सर्वं नश्यति ध्रुवम्। बहुनात्र किमुक्तेन शृणु त्वम् कुम्भसम्भवा। अत्रैव नाम्नो या शक्तिः पातकानाम् निवर्तने तन्निवर्त्यमघम् कर्तुम् नालम् लोकाश्चतुर्दश। यस्त्यक्त्वा नाम साहस्रम् पापहानिमभीप्सति स हि शीतनिवृत्त्यर्थम् हिमशैलम् निषेवते। भक्तो यः कीर्तये नित्यम् इदम् नाम सहस्रकम् तस्मै श्रीललिता देवी प्रीताभीष्टम् प्रयच्छति। अकीर्तयन्निदम् स्तोत्रम् कथम् भक्तो भविष्यति। नित्यम् सङ्कीर्तनासक्तः कीर्तयेत् पुण्यवासरे। सङ्क्रान्तौ विषुवे चैव स्वजन्मत्रितयेयने नवम्या वा चतुर्दश्याम् सीतायाम् शुक्रवासरे कीर्तयेन्नाम साहस्रम् पौर्णमास्याम् विशेषतः। पौर्णमास्याम् चन्द्रबिम्बे ध्यात्वा श्रीललिताम्बिकाम् पञ्चोपचारैः सम्पूज्य पठेन्नाम सहस्रकम्। सर्वे रोगाः प्रणश्यन्ति दीर्घायुष्यम् च विन्दति। अयम् आयुष्करो नाम प्रयोगः कल्पचोदितः। ज्वरार्तिम् शिरसि स्पृष्ट्वा पठेन्नाम सहस्रकम् तत्क्षणात् प्रशमम् याति शिरस्तोदोज्वरोऽपि च। सर्वव्याधिनिवृत्त्यर्थम् स्पृष्ट्वा भस्म जपेदिदम् तद्भस्मधारणादेव नश्यन्ति व्याधयक्षणात्। जलम् सम्मन्त्र्य कुम्भस्थम् नाम साहस्रतो मुने अभिषिञ्चेद्ग्रहग्रस्तान् ग्रहा नश्यन्ति तत्क्षणात्। सुधासागरमध्यस्थाम् ध्यात्वा श्रीललिताम्बिकाम् यः पठे नाम साहस्रम् विषम् तस्य विनश्यति। वन्ध्यानाम् पुत्रलाभाय नाम साहस्रमन्त्रितम् नवनीतम् प्रदद्यातु पुत्रलाभम् भवेद्ध्रुवम्। देव्याः पाशेन सम्बद्धाम् आकृष्णामङ्कुशेन च ध्यात्वा भीष्टाम् स्त्रियम् रात्रौ जपेन्नाम सहस्रकम्। आयाति स्वसमीपम् सा यद्यप्यन्तः पुरङ्गता। राजाकर्षणकामश्चेत् राजा वसददिन्मुखः। त्रिरात्रम् यः पठेदेतत् श्रीदेवी ध्यानतत्परः स राजा पारवस्येन तुरङ्गम् नाम तङ्गजम् आरुह्यायाति निकटम् दासवत् प्रणिपत्य च। तस्मै राज्यम् च कोशम् च ददात्येव वशङ्गतः। रहस्य नाम साहस्रम् यः कीर्तयति नित्यशः तन्मुखालोकमात्रेण मुह्य लोकत्रयम् मुने। यस्त्विदम् नाम साहस्रम् सकृत्पठति भक्तिमान् तस्य ये शस्त्रवस्तेषाम् निहन्ति शरभेश्वरः। यो वाभिचारम् कुरुते नाम साहस्रपाठके निर्वर्त्य तत्क्रियाम् हन्यात् तम् वै प्रत्यङ्गिरा स्वयम्। ये क्रूरदृष्ट्या वीक्षन्ते नाम साहस्रपाठकम् तासन्धान् कुरुते क्षिप्रम् स्वयम् मार्ताण्डभैरवः। धनम् यो हरते चोरो नाम साहस्रजापिनः। यत्र यत्र स्थितम् वापि क्षेत्रपालो निहन्तितम्। विद्यासु कुरुते वादम् यो विद्वान्नाम जापिना तस्य वाक्स्तम्भनम् सद्यः करोति न कुलेश्वरी। यो राजा कुरुते वैरम् नाम साहस्रजापिना चतुरङ्गबलम् तस्य दण्डिनी संहरे स्वयम्। यः पठे नाम साहस्रम् षण्मासम् भक्तिसंयुतः लक्ष्मीश्चाञ्चल्यरहिता सदा तिष्ठति तद्गृहे। मासमेकम् प्रतिदिनम् त्रिवारम् यः पठे नरः भारती तस्य जिह्वाग्ररङ्गे नृत्यति नित्यशः। यस्वेकवारम् पठति पक्षमात्रमतन्द्रितः मुह्यन्ति कामवशगा मृग्याक्षस्तस्य वीक्षणात्। यः पठे नाम साहस्रम् जन्म मध्ये सकृन्नरः तदृष्टिगोचराः सर्वे मुच्यन्ते सर्वकिल्बिषैः। यो वेत्ति नाम साहस्रम् तस्मै देयम् द्विजन्मने। अन्नम् वस्त्रम् धनम् धान्यम् नान्येभ्यस्तु कदाचन। श्रीमन्तराजम् यो वेत्ति श्रीचक्रम् यः समर्चति। यः कीर्तयति नामानि। तं सत्पात्रं विदुर्बुधाः। तस्मै देयं प्रयत्नेन श्रीदेवी प्रियमिच्छता। न कीर्तयति नामानि मन्त्रराजं न वेत्ति यः। पशुतुल्यस्य विज्ञेयः तस्मै दत्तं निरर्थकम्। परीक्ष विद्या विदुषः तेभ्यो दद्याद्विचक्षणः। श्रीमन्तराजसदृशो यथा मन्त्रो न विद्यते। देवता ललिता तुल्या यथा नास्ति घटोद्भवा। रहस्य नाम साहस्रतुल्या नास्ति तथा स्तुतिः। लिखित्वा पुस्तके यस्तु नाम साहस्रमुत्तमम्। समर्चयेत् सदा भक्त्या तस्य तुष्यति सुन्दरी। बहुनात्र किमुक्तेन शृणु त्वम् कुम्भसम्भवा। नानेन सदृशम् स्तोत्रम् सर्वतन्त्रेषु विद्यते। तस्मादुपासको नित्यम् कीर्तयेदिदमादरात्। येभिर्नाम सहस्रैस्तु श्रीचक्रम् योर्चयेत् सकृत्। पद्मैर्वा तुलसी पत्रैः कल्हारैर्वा कदम्बकैः चम्पकैर्जातिकुसुमैः मल्लिकाकरवीरकैः उत्पलैर्बिल्वपत्रैर्वा कुन्दकेसरपाटलैः अन्यैः सुगन्धिकुसुमैः केतकी माधवीमुखैः तस्य पुण्यफलम् वक्तुम् न शक्नोति महेश्वरः। सा वेत्ति ललिता देवी स्वचक्रार्चनजम् फलम्। अन्ये कथम् विजानीयुः ब्रह्माद्या स्वल्पमेधसः। प्रतिमासम् पौर्णमास्या येभिर्नाम सहस्रकैः रात्रौ यश्चक्रराजस्ता अर्चयेत् परदेवताम्। स एव ललिता रूपः सद्रूपा ललिता स्वयम्। न तयोर्विद्यते भेदो भेदकृत्पापकृद्भवेत्। महानवम्या यो भक्तः श्रीदेवीम् चक्रमध्यगाम् अर्चये नाम साहस्रैः तस्य मुक्तिः करे स्थिता। यस्तु नाम सहस्रेण शुक्रवारे समर्चयेत् चक्रराजे महादेवीम् तस्य पुण्यफलम् शृणु। सर्वान् कामानवाप्नोति सर्वसौभाग्यसंयुतः। पुत्रपौत्रादिसंयुक्तो भुक्त्वा भोगान्यगेप्सितान्। अन्ते श्रीललिता देव्याः सायुज्यमतिदुर्लभम्। प्रार्थनीयम् शिवाद्यैश्च प्राप्नोत्येव न संशयः। यः सहस्रम् ब्राह्मणानाम् येभिर्नाम सहस्रकैः समर्च्य भोजयेद्भक्त्या पायसापूपषड्रसैः तस्मै प्रीणाति ललिता स्वसाम्राज्यम् प्रयच्छति। न तस्य दुर्लभम् वस्तु त्रिषु लोकेषु विद्यते। निष्कामः कीर्तयेद्यस्तु नाम साहस्रमुत्तमम्। ब्रह्मज्ञानमवाप्नोति येन मुच्येत बन्धनात्। धनार्थी धनमाप्नोति यशोऽर्थी चाप्नुयादृशः। विद्यार्थी चाप्नुयाद्विद्याम् नाम साहस्रकीर्तनात्। नानेन सदृशम् स्तोत्रम् भोगमोक्षप्रदम् मुने। कीर्तनीयमिदम् तस्मात् भोगमोक्षार्थिभिर्नरैः। चतुराश्रयनिष्ठैश्च कीर्तनीयमिदम् सदा। स्वधर्मसमनुष्ठान वैकल्यपरिपूर्तये कलौ पापैकबहुले धर्मानुष्ठानवर्जिते। नाम सङ्कीर्तनम् मुक्त्वा नृणां नान्यत्परायणम्। लौकिकाद्वचनान्मुख्यम् विष्णुनामानुकीर्तनम्। विष्णुनाम सहस्राच्च शिवनामैकमुत्तमम्। शिवनाम सहस्राच्च देव्या नामैकमुत्तमम्। देवी नाम सहस्राणि कोटिशः सन्ति कुम्भज। तेषु मुख्यम् दशविधम् नाम साहस्रमुच्यते। गङ्गा भवानी गायत्री काली लक्ष्मी सरस्वती राजराजेश्वरी बाला श्यामला ललिता दश। गङ्गा भवानी गायत्री काली लक्ष्मी सरस्वती राजराजेश्वरी बाला श्यामला ललिता दश। गङ्गा भवानी गायत्री काली लक्ष्मी सरस्वती राजराजेश्वरी बाला श्यामला ललिता दश। रहस्य नाम साहस्रम् मुख्यम् दशसुते स्वती। तस्मात् कीर्तये नित्यम् कलिदोषनिवृत्तये। मुख्यम् श्रीमातृनामेति। न जानन्ति विमोहिताः। विष्णुनाम परा केचित् शिवनाम पराः परे। न कश्चिदपि लोकेषु ललिता नाम तत्परः। येनान्यदेवता नाम कीर्तितं जन्म कोटिषु। तस्यैव भवति श्रद्धा श्रीदेवी नाम कीर्तने। चरमे जन्मनि यथा श्रीविद्योपासको भवेत्। नाम साहस्रपाठश्च तथा चरम जन्मनि। यथैव विरला लोके श्रीविद्याचारवेदिनः तथैव विरला लोके नाम साहस्रपाठकाः। मन्त्रराजजपश्चैव चक्रराजार्चनं तथा रहस्य नाम पाठश्च नाल्पस्य तपसः फलम्। अपठन्नाम साहस्रम् प्रीणयेद्यो महेश्वरीम्। सचक्षुषा विना रूपम् पश्येदेव विमूढधीः। रहस्य नाम साहस्रम् त्यक्त्वा सिद्धिकामुकः। स भोजनम् विना नूनम् शून्यवृत्तिमभीप्सति। यो भक्तो ललिता देव्या स नित्यम् कीर्तयेदिदम्। नान्यथा प्रेयते देवी कल्पकोटिशतैरपि। तस्माद्रहस्य नामानि श्रीमातुः प्रयतः पठेत्। इति ते कथितं स्तोत्रम् रहस्यम् कुम्भसम्भव। नाविद्या वेदिने ब्रूयात् नाभक्ताय कदाचन। यथैव गोप्या श्रीविद्या तथा गोप्यमिदम् मुने। पशुतुल्येषु न ब्रूयात् जनेषु स्तोत्रमुत्तमम्। यो ददाति विमूढात्मा श्रीविद्यारहिताय च। तस्मै कुप्यन्ति योगिन्यो सोऽनर्धम् सुमहान् स्मृतः। रहस्य नाम साहस्रम् तस्मात् सङ्गोपयेदिदम्। स्वातन्त्र्येण मया नोक्तम् तवापि कलशोद्भव। ललिता प्रेरणेनैव मयोक्तम् स्तोत्रमुत्तमम्। कीर्तनीयमिदम् भक्त्या कुम्भयोने निरन्तरम्। तेन तुष्टा महादेवी तवाभीष्टम् प्रदास्यति। इत्युक्त्वा श्रीहयग्रीवः ध्यात्वा श्रीललिताम्बिकाम् आनन्दमग्नहृदयः सद्यः पुलकितोऽभवत्। इति श्रीब्रह्माण्डपुराणे उत्तरखण्डे श्रीहयग्रीव अगस्त्यसंवादे श्रीललिता रहस्यनामसाहस्रफलनिरूपणं नाम तृतीयोऽध्यायः समाप्तः।